नमः। ॐ सर्पासुमुखाय नमः। ॐ द्रक्षाय नमः। ॐ सर्वसाधनोत्तावाय नमः। ॐ चराचर्म नमः। ॐ सुचातिने समान नमः। ॐ रतिमोक्षणेश्वराय नमः। ॐ साधुरन्वे नमः। महादि ॐ आदित्यवसवे नमः। विश्वतामित्राय नमः। ॐ व्यासाय नमः। ॐ सर्वश्रेष्ठताय नमः। ॐ पद्याय नमः। ॐ केतवे नमः। ॐ सहस्राय नमः। ॐ मासाय नमः। ॐ वसाय नमः। ॐ संज्ञापनाय नमः। ॐ कलाय नमः। ॐ काष्ठाय नमः। ॐ लवेभ्यो नमः। ॐ मातृभ्यो नमः। ॐ मुहूर्ताक्षभ्यो नमः। ॐ क्षणभ्यो नमः। ॐ विष्णुक्षेत्राभ्यो नमः। ॐ प्रजा।